इदानीं षष्ठं श्लोकं वयं पश्यामः। 14 अध्याये श्लोकसङ्ख्या 6। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। वयं सर्वे मिलित्वा पठामः। तत्र सत्त्वं निर्मलत्वात्, तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम्, तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। ज्ञानसङ्गेन चानघ। सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। सर्वे पठितुं शक्नुवन्ति चिन्तयामि। अग्रिम तस्य पदच्छेदं प्रति वयं गच्छामः। तस्य तत्र सत्त्वं निर्मलत्वात् प्रकाशकम् अनामयम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकम् अनामयम्। निर्मलत्वात् प्रकाशकमनामयम् इति मिलित्वा लिखितमस्ति। तत्र निर्मलत्वात् प्रकाशकम् अनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च अनघ। चानघ इति अस्ति, च अनघ। इदानीं तस्य पदार्थः अस्ति तत्र इत्युक्ते सामान्यतया वयं जानीमः तत्र इत्येव अर्थः। सत्त्वम् इत्युक्ते अत्र सत्त्वगुणः इत्यर्थः। सत्त्वम् इत्युक्ते सत्त्वगुणः इत्यर्थः। निर्मलत्वात् मालिन्यरहितत्वात् इत्यर्थः। मालिन्यं नास्ति इति कारणेन मलिनं नास्ति। निर्मलत्वात् मालिन्यरहितत्वात् प्रकाशकं प्रकाशजनकमस्ति। तत् प्रकाशजनकमस्ति। प्रकाशकम् इत्युक्ते प्रकाशजनकम् इत्यर्थः। अनामयं विकाररहितम् इत्यर्थः। सुखसङ्गेन सुखेन सम्बन्धम्। सङ्घः इत्युक्ते सम्बन्धः। सुखेन सुखेन सह सम्बन्धः। बध्नाति तस्य बन्धनं भवति। सत्त्वगुणं यदा भवति सत्त्वगुणेन कथं बध्नाति? सुखेन सह तत्र बध्नाति, बन्धितं भवति। ज्ञानसङ्गेन ज्ञानसम्बन्धं च अनघ। हे अर्जुन पापरहिता इत्यर्थः अनघ। तदेव अर्जुन इति आह्वयति। अर्जुनं वदति। किं वदति? तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम्। तत्र सत्त्वगुणः मालिन्यराहित्यकारणेन, मालिन्यं नास्ति इति कारणेन, अज्ञानं तत्र नास्ति इति कारणेन तत् प्रकाशकमस्ति, तत् विकाररहितमस्ति। तेन किं भवति?
सुखेन सह सम्बन्धः भवति तेन सुखेन तत्र बन्धनं भवति ज्ञानसङ्घेन ज्ञानसम्बन्धं च एवं भवति इत्यर्थः अन्वयं पश्यामः तस्य अनघ प्रथममेव आह्वयति हे अनघ हे पापरहिता तत्र सत्त्वं तत्र गुणत्रय विषये एव अत्र वदन्तः सन्ति तत्र पूर्वश्लोकतः तस्य अन्वयः भवति तत्र यद् उक्तं तत्र सत्त्वगुणं त्रिषु गुणेषु सत्त्वगुणं निर्मलत्वात् प्रकाशकम् अनामयं सुखसङ्घेन च ज्ञानसङ्घेन बध्नाति सुखसङ्घेन ज्ञानसङ्घेन च बध्नाति इत्यर्थः सामान्यः अर्थः अत्र दत्तमस्ति पश्यन्तु हे पापरहिता अनघ इत्युक्ते अर्जुनम् आह्वयति हे पापरहिता त्रिषु अपि गुणेषु सत्त्वगुणः निर्मलम् इत्यतः प्रकाशजनकं पुनश्च विकाररहितं च सुखसम्बन्धेन पुनश्च ज्ञानसम्बन्धेन च तत् गुणयुक्तान् बध्नाति सत्त्वगुणयुक्ताः ये सन्ति तेषाम् अपि बन्धनं भवति कथं तेषां बन्धनं भवति इति वदति सुखसङ्घेन सुखेन तेषां बन्धनं भवति इति अर्थः सुखेन एव तेषां बन्धनं तत्र साधयति इति उक्तवन्तः तत्र सामान्यः अर्थः वयम् इदानीं ज्ञातवन्तः स्युः कथं भवति तस्य सामान्यः अर्थः सामान्य अर्थः अस्ति पश्यतु तत्र सत्त्वगुणम् इति यदस्ति सत्त्वगुणं तत्र इत्युक्ते कः अर्थः त्रिगुणेषु सत्त्वगुणं निर्मलमस्ति इति कारणेन तत् प्रकाशकमस्ति दोषरहितमस्ति किन्तु सत्त्वगुणं सुखेन सह सम्बन्धः इति कारणेन ज्ञानसङ्घेन सुखसङ्घेन च तस्य बन्धनं भवति तत्र शाङ्करभाष्ये कथं वदति इति पश्यामः निर्मलत्वात् स्फटिकमणिरिव प्रकाशकम् अनामयं निरुपद्रवं सत्त्वं तद् बध्नाति पश्यतु कथम् उक्तवन्तः इति निर्मलत्वात् निर्मलमस्ति इति कारणेन किं भवति तद् प्रकाशकमस्ति कथं प्रकाशकमस्ति स्फटिकमणिरिव पश्यतु एकस्य प्रकाशस्य एकः दीपः अस्ति इति चिन्तयतु तस्य पुरतः एकं स्फटिकं वयं स्थापयामः चेत् स्फटिके मालिन्यं नास्ति चेत् तत्र प्रकाशः यत्र प्रकाशः अस्ति सः प्रकाशः स्फटिके अस्ति इव इति वयं चिन्तयामः स्फटिके प्रकाशः अस्ति इव भवति किन्तु वस्तुतया प्रकाशः स्फटिके अस्ति वा न केन कारणेन स्फटिके प्रकाशः इव वयं चिन्तयामः तद् नैर्मल्यम् इति कारणेन निर्मलम् इति कारणेन अस्माकं चिन्तने स्फटिकमणिः एव प्रकाशयुक्तम् अस्ति इव अस्माकं मनसि भवति इति उक्तवन्तः तत् कथम् इति आचार्यः वदति सुखसङ्घेन सुखेन सह सम्बन्धः अस्ति इति कारणेन अहम् इत्युक्ते आत्मा कथं वदति सुखी अहम् इति विषयभूतस्य सुखस्य विषयिणि आत्मनि संश्लेषावादनम् एव सुखे संजनम् इति सा एषा अविद्या वस्तुतया सुखे
नास्ति किल, किन्तु अहं सुखी अस्मि इति कथं वदति? स्फटिकमणि मध्ये यदा प्रकाशः भवति, इत्युक्ते अहम् उक्तवान् एकत्र एकः दीपः अस्ति, तस्य पुरतः एक स्फटिकमणिः अस्ति इति चिन्तयतु। स्फटिकमणिमध्ये मालिन्यं नास्ति चेत् किं भवति? तत्र प्रकाशः तत्र अस्ति इव भवति। प्रकाशस्य प्रतिध्वनि प्रतिरूपं तत्र वयं पश्यामः। स्फटिके प्रकाशः अस्ति इव भवति। स्फटिकमेव प्रकाशयति इति वयं चिन्तयामः। एवमेव सुखेन सह सम्बन्धः भवति इति कारणेन आत्मा स्वयं अहम् एवं वदामि, अहं कथं वदामि? अहं सुखी अस्मि इति वदामि। इति विषयभूतस्य सुखस्य विषयिणी आत्मनि संश्लेषापादनं मृषा एव सुखे सञ्जनम् इति। सा एषा अविद्या। केन कारणेन तादृशं वदति? अविद्याकारणेन एव, अज्ञानकारणेन एव वयम् अहं सुखी अस्मि इति वदामः। वस्तुतः अहं न सुखी। तत्र सत्त्वगुणस्य गुणः अस्ति सुखं। सुखेन सह अहं सम्बन्धं कल्पयामि, एवम् अहं वदामि अहं सुखी अस्मि इति वदति। अविद्या न हि विषयधर्मः, विषयिणः भवति। इच्छादि च धृत्यन्तं क्षेत्रस्य एव विषयस्य धर्म इति उक्तं भगवता। भगवान् किम् उक्तवान् इदानीं? विषयस्य न तद् सुखं गुणं यदस्ति, विषयी तद् मम इति चिन्तयति। एवमेव स्वस्य धर्म इति वयं चिन्तयामः। वस्तुतः स्वस्य धर्म न तद् खलु। तद् कस्य धर्म अस्ति? वस्तुतः तत् आत्मनः न, किन्तु नैर्मल्यकारणेन निर्मलम् अस्ति इति कारणेन स्वयं वयं किं वदामः? शुद्धम् अस्ति इति वयं तत्र वदामः। शुद्धम् अस्ति इति विचिन्त्य किं भवति? शुद्धम् इति कारणेन शुद्धमस्ति इति वदामः इति कारणेन तत्र अस्माकम् एका धारणा भवति, अहं सुखी अस्मि इति एक चिन्तनं भवति इति तत्र शाङ्करभाष्ये आचार्यैः उक्तमस्ति। तथा ज्ञानसङ्गेन च ज्ञानम् इति सुख साहचर्यात् क्षेत्रस्य एव अन्तःकरणस्य धर्मो न आत्मनः आत्मधर्मत्वे संगानुपपत्ते बन्धानुपपत्ते च सुखं सुखे इव ज्ञानादौ संगो मन्तव्यो। तत्र अस्माभिः अहं सुखी इति चिन्तनं केन कारणेन भवति इति वदति। अहं सुखी इति केन कारणेन वयं चिन्तयामः? सुखेन सह सम्बन्धं स्थापयति। यदा स्फटिकं प्रकाशयति इव वयं चिन्तयामः, इत्युक्ते अस्माकम् अन्तःकरणे आत्मदीपः अस्ति किल, तस्य पृष्ठतः एकः आत्मा अस्ति। इत्युक्ते आत्मा प्रकाशस्वरूपी अस्ति इति कारणेन अत्र किं वदति? प्रकाशः अस्ति इति वदति। तत्र प्रकाशः अस्ति चेदपि वयं शरीरमेव, एतत् शरीरमेव वयं वदामः
अहं सुखी अस्मि इति अत्र आत्मविषये अहम् इति न वदामः अस्माकम् अन्तः विद्यमान चैतन्यम् एव सुखम् इति वयं न चिन्तयामः इदानीं तत्र नाम अथवा रूपं भवति किल इदानीं अहं कथं वदामि पद्मकुमारः सुखी अस्मि इति अहं वदामि नाम्नि अहं तस्य आरोपणं करोमि अथवा एतत् शरीरं दर्शयित्वा अहं सुखी अस्मि इति अहं वदामि किन्तु वस्तुतया तत्र सुखम् इति कारणेन सुखम् इति यदस्ति तेन सह मम आत्मनः बन्धनमभवत् केन सह बन्धनमभवत् शरीरेण सह इति तत्र वदति किन्तु तत् कथं तत् सम्भवति सुखमपि बन्धनस्य कारणमेव इति अत्र समर्थयति सुखं भवतु दुःखं भवतु तत्सर्वम् आत्मनः न तत्सर्वम् अस्माकं शरीरस्य अथवा मनसः अथवा इन्द्रियाणाम् एतेन सह बन्धनं प्राप्नोति इति कारणेन एव वयम् अहं सुखी अस्मि अहं दुःखी अस्मि इति सर्वं चिन्तयामः तत्र केन कारणेन तद् भवति सत्त्वगुणकारणेन एव अहम् एवं चिन्तयामः इति उक्तवन्तः ज्ञानेन सह सम्बन्धः अस्ति सुखेन सह सम्बन्धः अस्ति एतत् द्वयमपि मेलयित्वा एव अत्र क्षेत्रांशः यदस्ति इत्युक्ते अन्तःकरणस्य उपाधि तद् किमपि आत्मनः नास्ति आत्मनः उपाधि एव एतत् सर्वम् एतयोः सम्बन्धः कदापि न भवति इति उक्त्वा सुखे यदा अस्माकं सम्बन्धः भवति तादृशमेव सङ्गः भवति इति ज्ञातव्यम् इति वदति पश्यतु तत्र सत्त्वं निर्मलत्वात् गुणत्रयः भवति किल तत्र गुणत्रयः सन्ति इति कारणेन तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सत्त्वगुणस्य प्रकाशस्वरूपमस्ति इति अवगमनार्थमेव वदति यदा स्फटिके स्फटिकस्य प्रकाशः अस्ति इति वयं चिन्तयामः तादृशरीत्या एव अस्माकम् अन्तः विद्यमान आत्मनः सत्त्वगुणमस्ति चेत् अस्माकं सत्त्वगुणमस्ति चेत् सुखेन सह तस्य प्रकाशः भवति बहिः दृश्यते तदा वयं किं वदामः अहं सुखी अस्मि इति वदामः वस्तुतः अहं तत्र सुखी वा मम सुखमपि नास्ति दुःखमपि नास्ति केन कारणेन अहं सुखी इति अनुभवामि सत्त्वगुणसम्बन्धकारणेन नैर्मल्यकारणेन निर्मलत्वमस्ति इति कारणेन सुखरूपेण तस्य प्रकाशः भवति तस्य अवगमनं भवति इत्यर्थम् अग्रिम श्लोकं पश्यामः रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् पुनः अपि पठामः रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् मिलित्वा पठामः रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् पदच्छेदं रजो इति अस्ति रजः रजोगुणः इत्यर्थः रजः रागात्मकं विद्धि
തൃഷ്ണാസംഗസമുദ്ഭവം. പശ്യതു, ഏകമേവ പദം, തൃഷ്ണാസംഗസമുദ്ഭവം. അനന്തരം തന്നിബധ്നാതി, തത് നിബധ്നാതി. കൗന്തേയ, तत्र लेखने मिलित्वा एव नकारं तकारं, कौन्तेय, हे कौन्तेय, तत्र दीर्घं न भवेत्, कौन्तेय इति अस्ति। हे कौन्तेय, हे कुन्तीपुत्र इत्यर्थः। कर्मसङ्गेन देहिनम्, एकैक गुणः तत्त्वगुण सहितं कथं भवति इति वदति, अनन्तरं रजोगुण कथं भवति इति वदति। पदार्थं पश्यामः। रजः रागात्मकं विद्धि तृष्णासङ्गसमुद्भवं, तद् निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तत्र रजः इत्युक्ते तत्र सत्त्व इत्युक्ते सत्त्वगुणः इति उक्तमस्ति। तादृशमेव अत्र रजः इत्युक्ते रजोगुणः। रागात्मकं रजोगुण अस्ति चेत् किं भवति? इच्छाः भवन्ति अस्माकं, तत् करणीयम् एतत् करणीयं, कर्मसु इच्छा भवति। इच्छापूरकं रागात्मकं विद्धि जानीहि। रजोगुणः अस्ति वा इति कथम् अस्माभिः ज्ञातव्यम् इत्युक्ते तत् अस्माकं बहुविध इच्छाः भवन्ति, आग्रहाः भवन्ति। एवमेव तस्य अवगमनं वयं कुर्मः। तृष्णासङ्गसमुद्भवं, तृष्णा भवति, कामः, आसक्तिः इत्यादि जनयति। एकस्मिन् अधिकरजोगुणमस्ति चेत् सः सर्वदापि कर्मकुशलः भवति। तत् करणीयम् एतत् करणीयं, तत् प्राप्तव्यम् एतत् प्राप्तव्यम् इत्यादि चिन्तनानि भवति। तद् निबध्नाति, तेन एव तस्य आत्मनः बन्धनं करोति। पश्यतु, सत्त्वगुणमस्ति चेत् कथं बन्धनं करोति? सुखेन बन्धनं करोति। सुखम्, अहं सुखी अस्मि इति विचिन्त्य, सुखमेव आत्मनः गुणः इति विचिन्त्य उपविशति इति कारणेन सुखेन सम्बन्धः भवति। अत्र रजोगुणः एव भवति चेत् कथं बन्धनं करोति? तृष्णासङ्गसमुद्भवं, कामासक्तिः इत्यादि भवति, आग्रहाः, इच्छाः, तेन तस्य बन्धनं भवति। हे कौन्तेय, हे अर्जुन, कर्मसङ्गेन, कर्म यदा भवति कर्मणा सह तस्य सम्बन्धः भवति। बलसम्बन्धेन देहिनं, जीवात्मा भवति किल, तस्य परमात्मना सह कथं सम्बन्धं करोति? जीवात्मनः सह परमात्मना सह सम्बन्धः रजोगुणयुक्तः अस्ति चेत् इच्छाकारणेन, आग्रहकारणेन, कर्मकारणेन तस्य सम्बन्धः। एकैकस्य कर्म कारणेन भवति, सुखकारणेन भवति, भिन्नभिन्नकारणेन। एकं वयं पश्यामः चेत् तस्य सम्बन्धः केन सह अस्ति इति वयं कथम् अवगमनं कुर्मः? तस्य गुणविषये वयं विचारं कुर्मः। तस्य गुणान् वयं पश्यामः। एकः मनुष्यः अस्ति इति चिन्तयतु, सः सर्वदा किमपि कार्यं कर्तुम् इच्छति, सर्वदापि कर्मनिरतः अस्ति चेत् तस्मिन् रजोगुणः एव अधिकः अस्ति। त्रिगुणात्मकमेव भवति शरीरं, किन्तु तदापि रजोगुणस्य आधिक्यमस्ति इति वयम् अवगन्तुं शक्नुमः। अन्य एकः अस्ति, सः सुखेन सर्वदा भवितुम् इच्छति, तादृशकार्याणि करोति चेत् वयं किम् अवगच्छामः? सुखी अस्ति, अहं सुखी अस्मि इति स्वयं सः वदति चेत् तस्मिन् सत्त्वगुण अधिकमस्ति इति वयम् अवगन्तुं शक्नुमः।
രജോരാഗാത്മകം വിദ്ധി തൃഷ്ണാസംഗസമുദ്ഭവം തന്നിബധ്നാതി കൗന്തേയ കർമ്മസംഗേന ദേഹിനം. അന്വയം പശ്യാമः തസ്യ. കൗന്തേയ നകാരം തകാരം മിളിത്വ ഹേ കൗന്തേയ രാഗാത്മകം രജഃ തൃഷ്ണാസംഗ സമുദ്ഭവം വിദ്ധി തത് ദേഹിനം കർമ്മസംഗേന നിബധ്നാതി. സാമാന്യ അർത്ഥഃ താത്പര്യം പശ്യാമः. ഹേ അർജുന, കൗന്തേയ ഇത്യുക്തെ കുന്തിപുത്ര, ഹേ അർജുന, രാഗരൂപകം രജഃ രജോ ഗുണഃ അസ്തി ചേത് കാമഃ തഥാ ആസക്തിഃ ഉത്പാദകം. തത്ര ഏകസ്മിन् അധികം രജോ ഗുണഃ അസ്തി ചേത്, രജോ ഗുണസ്യ ആധിക്യം അസ്തി ചേത് തസ്മിन् കാമഃ ഭവതി. തത്കരണീയം ഏതത്കരണീയം ഇതി ഭവതി. രജഃ താവത് ജീവാത്മനം കർമ്മ തഥാ തസ്യ ഫലോപഭോഗഃ ഉപയുജ്യ ബധ്നാതി. തത്ര കർമ്മണഃ ഫലം ഏതേന സഹ ആത്മനാ സഹ തസ്യ സംബന്ധഃ ഭവതി ഇതി വദതി. പശ്യതു. രജോരാഗാത്മകം വിദ്ധി തൃഷ്ണാസംഗസമുദ്ഭവം. രജോ ഗുണമസ്തി ചേത് രജോരാഗാത്മകം വിദ്ധി കഥം ഭവതി? തൃഷ്ണാസംഗസമുദ്ഭവം. രാഗാത്മകമസ്തി രജോ ഗുണഃ തത് തൃഷ്ണ ആസക്തി ഏതസ്യ സർവസ്യ ഉത്പാദനം കരോതി ഇതി അവഗച്ഛതു. ഹേ കുന്തിപുത്ര, കർമ്മ വിഷയെ തസ്യ ആസക്തിഃ ഭവതി ചേത് സഹ രജോ ഗുണയുക്തഃ അസ്തി ഇതി വയം വക്തും അഥവാ വയം ജ്ഞാതും ശക്നുമഃ ഇത്യർത്ഥഃ. തത്ര രജോ ഗുണയുക്തഃ ഭവതി ചേത് ശാങ്കരഭാഷ്ये ഭഗവാൻ തസ്യ വിവരണം കരോതി, അർത്ഥദാനം കരോതി. രജോ രാഗാത്മകം കേന കാരണേന? രഞ്ജനാത് രാഗോ രഞ്ജനാത് ഏവ രാഗഃ ഇതി പദം ഭവതി. ഗൈരികാദിവത് രാഗാത്മകം വിദ്ധി ജാനീഹി. പശ്യതു. തത് രാഗാത്മകമസ്തി ഇതി കാരണേന ഏവം അവഗച്ഛതു. കിം? രഞ്ജനാത് രാഗഃ ഇതി അവഗച്ഛതു. തൃഷ്ണാസംഗസമുദ്ഭവം. തൃഷ്ണ അപ്രാപ്ത അഭിലാഷഃ. തൃഷ്ണ ഇത്യുക്തെ തസ്യ കः അർത്ഥः? ന പ്രാപ്തം അഥവാ പ്രാപ്തും കഷ്ടമസ്തി തത് പ്രാപ്തവ്യം ഇതി ഇച്ഛ. തസ്യ നാമ ഏവ തൃഷ്ണ ഇതി വദതി. തൃഷ്ണ ഇത്യുക്തെ അപ്രാപ്ത അഭിലാഷഃ. ആസംഗഃ പ്രാപ്തേ വിഷയെ മനസഃ പ്രീതിലക്ഷണഃ സംശ്ലേഷഃ. സംശ്ലേഷഃ ഇത്യുക്തെ യത്കിമപി പ്രാപ്തമസ്തി തത്ര പ്രീതിഃ. വിഷയെ മനസഃ പ്രീതിലക്ഷണഃ സംശ്ലേഷഃ. തൃഷ്ണാസംഗയോः സമുദ്ഭവം തൃഷ്ണാസംഗസമുദ്ഭവം. അത്ര തൃഷ്ണാസംഗസമുദ്ഭവം അസ്തി. കിം? രജോ ഗുണഃ. തേന കാരണേന തസ്യ ബന്ധനം ഭവതി ഇതി ഭവതി. രജോ ഗുണ കാരണേന തസ്യ ബന്ധനം കരോതി. രജോ ഗുണം രാഗാത്മകമസ്തി. ഗൈരികം ഇത്യുക്തെ വർണ്ണഃ ഏവ. ഗൗരവർണ്ണഃ ഇത്യുക്തെ കാഷായ വർണ്ണഃ. താദൃശമസ്തി തസ്യ രാഗസ്യ വർണ്ണഃ. തത് രാഗാത്മകമസ്തി. അന്യത് യത് ന പ്രാപ്തം തത് പ്രാപ്തുമിച്ഛ തസ്യ നാമ അസ്തി തൃഷ്ണ. അന്യത് യത് പ്രാപ്തം തത്ര പ്രീതിപൂർവകം മനഃ ആശ്ലേഷം കൃത്വാ ആലിംഗനം കൃത്വാ ഉപവിശതി തസ്യ നാമ അസ്തി ആസംഗം ആസക്തിഃ. അപ്പൊ ഏവം കഥം വദാമः? തൃഷ്ണ ആസംഗ. കുത്ര അസ്മാകം പ്രാപ്തം നാസ്തി അഥവാ പ്രാപ്ത
वस्ते अधिक इच्छया तद् न त्यजति तत्रैव प्रीत्या उपविशति एतादृश स्वभावः भवति कस्य रजोगुणयुक्तस्य तत् निबध्नाति तत् रजः कौन्तेय कर्मसङ्गे न दृष्टादृष्टार्थेषु कर्मसु सञ्जनं तत्परता कर्मसङ्गः तेन निबध्नाति रजो देहिनम् रजः रजोगुणः हे कुन्तीपुत्र कर्मासक्ति कारणेन रजोगुणः कथं बन्धनं करोति कर्मासक्ति कारणेन बन्धनं करोति तस्मिन् यस्य अधिक रजोगुणः अस्ति तत्र कर्मणि तस्य आसक्तिः भवति सर्वदा किमपि करणीयं यदि इच्छा भवति सः अपि विषयसम्बन्धितः भवति कथं कर्मणि तस्य इच्छा अस्ति इति कारणेन से कारणं किमिति वदति कर्म आसक्ति तेन कारणेन आसक्तिः भवति इति कारणेन तस्यापि तत्र बन्धः भवति सत्त्वगुणकारणेन कथं सम्बन्धः भवति इति पूर्वश्लोके उक्तम् इदानीं रजोगुणकारणेन कथं सम्बन्धः भवति इति वदति सत्त्वगुणं सुखकारणेन अहं सुखी अस्मि इति विचिन्त्य तत्र सम्बन्धः भवति अत्र तृष्णाकारणेन इच्छाकारणेन कर्मणि तत् करोमि एतत् करोमि इति कर्मकारणेन तस्य सम्बन्धः भवति इति उक्तं कस्य यस्य अधिकं रजोगुणः अस्ति तस्य तमोगुण इतः परं तमोगुणस्य विषये वदेत् अग्रिमश्लोकं पश्यामः तमस्त्वज्ञानजं तमः तमो तमः इत्युक्ते तत्र कः अर्थः तमो गुणः इत्यर्थः तमः कथं भवति इति वदति तमस्त्वज्ञानजं विद्धि तमस्त्वज्ञानजम् अज्ञानजम् इत्यर्थः तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभि तन्निबध्नाति भारत हे भारत हे अर्जुन तमस्त्वज्ञानजं विद्धि पुनः एकवारं पठामः तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां तमोगुणः तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां कथं तद् भवति प्रमादालस्य निद्राभि तन्निबध्नाति भारत प्रमादम् आलस्यं निद्रा प्रमादालस्य निद्राभि तन्निबध्नाति भारत सर्वे मिलित्वा पठामः तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभि तन्निबध्नाति भारत पदच्छेदं पश्यामः तमः तु तमस्त्वज्ञानजं कथं पदच्छेदं कुर्मः तमः तु अज्ञानजं तमः तु तमस्तु तमस्त्वज्ञानजं तमः तु अज्ञानजं तमस्त्वज्ञानजं विद्धि तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां मोहनम् इत्येव सर्वदेहिनाम् अनन्तरं प्रमादालस्य निद्रा प्रमादालस्य निद्राभिः प्रमाद आलस्य निद्रा त्रयमपि मिलित्वा लिखितमस्ति प्रमादालस्य निद्राभि तद् निबध्नाति कौन्तेय तद् निबध्नाति हे कौन्तेय
हे कुन्तीपुत्र हे अर्जुन तमो गुणप्रधानी अस्ति चेत् कथं बन्धनं भवति इति अत्र वदति। पदानि कानि? तमः तु अज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तत् निबध्नाति कौन्तेय। पदानाम् अर्थं पश्यामः। तमः तु तमो गुणः तावत् तमो गुणः कथं भवति इति वदति। तमो गुणयुक्तः अस्ति चेत् वयं कथम् अवगन्तुं शक्नुमः? अज्ञानजम् अज्ञानात् उत्पन्नम्। अज्ञानात् किम् उत्पन्नमस्ति? मोहः। मोहजनकमस्ति अज्ञानम् इति भवान् अवगच्छतु। तेन सर्वदेहिनां देहं यः यः स्वीकृतवान् तादृश सर्वेषामपि सर्वदेहिनाम् अपि कथं तद् दृश्यते? प्रमाद आलस्य निद्राभिः। प्रमादः आलस्यं निद्रा इत्यादिभिः तद् तमो गुणः निबध्नाति। किमर्थम् एतत् सर्वं वदति? एकत्र सत्त्वगुणः अस्ति वा तमोगुणः अस्ति वा रजोगुणः अस्ति वा इति वयं कथम् अवगच्छामः इति वदति। सत्त्वगुणः अस्ति चेत् सुखासक्तिकारणेन सुखेन तस्य बन्धनं भवति। रजोगुणः अस्ति चेत् कर्मसु तस्य इच्छा भवति। सर्वदापि तत् प्राप्तव्यम् एतत् प्राप्तव्यम् इत्यादि कर्मनिरतः भवति। तमोगुणयुक्तः अस्ति चेत् कथं तस्य लक्षणं किमस्ति? प्रमादालस्य निद्राभिः। प्रमादः भवति, आलस्यम् इत्युक्ते जडत्वं भवति, निद्रा भवति। सर्वदा अपि किमपि कार्यं कर्तुम् उत्साहः न भवति। जडरूपेण सर्वत्र यः उपविशति तादृशरूपेण यः व्यवहरति तस्मिन् अधिकः तमो गुणः अस्ति इति वयम् अवगन्तुं शक्नुमः इति वदति। अन्वयः एतस्य अन्वयः अस्ति भारत। हे भारत हे अर्जुन सर्वदेहिनाम् अज्ञानजं विद्धि। सर्वेषाम् अपि अन्तरङ्गे तमोगुणः भवति। तद् केन कारणेन भवति? अज्ञानकारणेन। अज्ञानतः तस्य जन्म भवति। तद् मोहनं तद् जनान् कथं करोति? मोहयति। तमः तु प्रमाद आलस्य निद्राभिः निबध्नाति। एवं तद् जटे एव मनुष्यस्य बन्धनं करोति। प्रमादम् आलस्यं निद्रा इत्यादि कारणेन तमो गुणः भवति इति उक्तवन्तः। तस्य तात्पर्यं हे अर्जुन सर्वानपि मोहमार्गे प्रेरयति अयं गुणः। तमो गुणः सर्वानपि कुत्र नयति? मोहः भवति। तेषां तत् सर्वं प्राप्तव्यम् इति इच्छा भवति। तमो गुणः तावत् अज्ञानं। तस्मिन् कथं भवति? सर्वदा आलस्यं भवति, निद्रा भवति किल? तमो गुणः तावत् अज्ञानम् आलस्यं निद्रा। प्रमादः इत्युक्ते तस्मिन् विषये सम्यक् न जानाति। अज्ञानम् अज्ञानकारणेन एव सः तमोगुणयुक्तः भवति। तत्र किं करोति? सः बहु अलसः भवति। किमपि कार्यं कर्तुम् इच्छा एव न भवति। रजोगुणः अपि न्यूनः भवति तस्मिन्। अनन्तरं तेन कारणेन तस्य स्वरूपं किं बहिः कथमागच्छति? सर्वदापि निद्रां करोति सः इत्यादिभिः देहिनः बध्नाति। निद्रया वा आलस्येन वा अज्ञानेन वा तमोगुणयुक्तस्य बन्धनं भवति इति गुणत्रयविषये अपि उक्तवन्तः। सत्त्वगुणस्य बन्धनं सुखेन भवति। तत्र निर्मलत्वम् एव तस्य लक्षणमस्ति। नैर्मल्यकारणेन सत्त्वगुणयुक्तः सुखेन सह बन्धनमस्ति इति भाति बहिः।
रजोगुणयुक्तः सर्वदापि उत्साही भवति, कर्म कर्तुम् इच्छा भवति, तादृशरूपेण कर्मणि सर्वदा आसक्तः भवति। तमो गुणयुक्तः भवति चेत् सर्वदापि अलसः भवति, निद्रायां तस्य तात्पर्यं भवति, तादृशदेही भवति। तादृश गुणत्रयस्यापि विवरणं तत्र कृतमस्ति। तमस्त्वज्ञानजं विद्धि तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभि स्तन्निबध्नाति भारत। कथं भवति इति पश्यतु। हे अर्जुन, सर्वानपि मोहमार्गे प्रेरयति अयं गुणः, इत्युक्ते तमोगुणः। तमोगुणः तावत् अज्ञानम्, आलस्यं, निद्रा इत्यादिभिः देहिनः बध्नाति। गुणत्रयमपि बन्धनमेव करोति इति उक्तवन्तः। तमोगुणं कुतः उत्पन्नं भवति इति वदति, अज्ञानात् तद् भवति इति भवति। तद् मोहं जनयति। तत् किं किं करोति? अश्रद्धा, तदेव प्रमादम् इति वदति। आलस्यम्, अनन्तरं निद्रा, तत्र एव तस्य बन्धः भवति। भाष्ये भगवान् भाष्यकारः एवं वदति, तमः तृतीयो गुणः अज्ञानजम्, अज्ञानात् जातम् अज्ञानजम् इत्यर्थः। अज्ञानजं विद्धि मोहनं मोहकरम् अविवेककरं सर्वदेहिनां सर्वेषां देहवतां प्रमाद आलस्य निद्राभिः, प्रमादः च आलस्यं च निद्रा च प्रमाद आलस्य निद्रा, ताभिः प्रमाद आलस्य निद्राभिः तद् तमो निबध्नाति भारत। हे भारत, हे अर्जुन, प्रमादेन आलस्येन अथवा निद्रया च बन्धनं भवति। सर्वदेहिनामपि तमोगुणः अपि भवति। तद् कथं? व्यामोहं करोति। केन कारणेन? अविवेककारणेन। तमः अज्ञानतः एव उत्पत्तिं प्राप्नोति। तेन कारणेन किं भवति? प्रमादं, तदस्ति वा एतदस्ति वा इति अस्पष्टता, अश्रद्धाकारणेन। अनन्तरम् आलस्यं, निद्रा, एतेन कारणेन तद् बन्धनं करोति। इदानीं त्रिविधम् अत्र उक्तवन्तः। सत्त्वगुणयुक्तः कथं भवति, रजोगुणयुक्तः कथं भवति, तमोगुणयुक्तः कथं भवति। सत्त्वगुणे चेत् सुखे तस्य आसक्तिः भवति, तेन बन्धनं प्राप्नोति। कथं सत्त्वगुणयुक्तः भवितुं शक्नोति? नैर्मल्यकारणेन, निर्मलत्वकारणेन। मालिन्यं वयं निष्कासयामः चेत् सत्त्वगुणयुक्तजीवनं वयं कर्तुं शक्नुमः। रजोगुणः कथं भवति? तत्र रजोगुणयुक्तः अस्ति इति कथम् अवगच्छामः? तस्य सर्वदापि आसक्तिः भवति, इच्छा भवति, सर्वदा कर्मणि निरतः भवति, कार्याणि कर्तुं सर्वदा उत्साहः भवति। सः एव रजोगुणयुक्तः अस्ति, तस्यापि बन्धनं भवति। तमोगुणयुक्तः चेत् किमपि कर्तुम् इच्छा न भवति, सर्वदापि जडरूपेण उपविशति, निद्रा, आलस्यम्, अश्रद्धा, प्रमाद आलस्य निद्राभिः तस्य सम्बन्धः भवति इति गुणत्रयाणामपि विषये अत्र उक्तवन्तः। अनन्तरं शाङ्करभाष्ये वदति, पुनः गुणानां व्यापारः संक्षेपतः उच्यते। यद् पूर्वम् उक्तं तद् पुनः अपि त्रयमपि मिलित्वा अग्रिमश्लोके अस्मान् बोधयति। अग्रिमश्लोकं पश्यामः। सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत, ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युतः। पश्यतु, यद्यद् पूर्वमुक्तवन्तः तत्त्रयमपि
सङ्ग्रहरूपेण अस्मिन् श्लोके अस्ति। पदच्छेदः सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत। सर्वं प्रत्येकं पदं पदमेव लिखितमस्ति। ज्ञानमावृत्य तु तमः प्रमादे संजयति उत इति पदच्छेदः। सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युतः। पदार्थं पश्यामः। सत्त्वम् इत्युक्ते सत्त्वगुणः, यत्र रजः इत्युक्ते रजोगुणः इति वयं दृष्टवन्तः। सत्त्वम् इत्युक्ते सत्त्वगुणः। अत्र सुखे सत्त्वं कथं भवति इति उक्तवन्तः। आनन्दे सुखे भवति सत्त्वं। सन्तोषः भवति यदा सत्त्वगुणे भवति चेत्। संतृप्तः भवति सः सर्वदा। संचयति प्रापयति। सत्त्वगुणयुक्तः चेत् सुखमय जीवनं भवति, सुखं प्राप्नोति। किन्तु तस्यापि बन्धनमस्ति, सुखेन सह बन्धनं करोति। रजोगुणयुक्तः चेत् कर्मणि कर्ममार्गे सः भविष्यति, सः भवति इति वदति। हे भारत, सत्त्वगुणयुक्तः चेत् सुखे, रजोगुणयुक्तः चेत् कर्मणि संचयति। तमोगुणः भवति चेत् किं भवति? ज्ञानमावृत्य, ज्ञानस्य आवरणं भवति तत्र। ज्ञानमावृत्य तु तमः। तमोगुणयुक्तः चेत् ज्ञानस्य आवरणं कृत्वा ज्ञानस्य प्रकाशः बहिः न आगच्छति तस्मिन्। तेन कारणेन सः कथं जीवनं करोति? प्रमादे आदि प्रमादम् इति सः अज्ञाने निमग्नः भवति, अश्रद्धा भवति तस्य सर्वत्र। गुणत्रयस्यापि विवरणम् अत्र कृतवन्तः। अनन्तरम् एकैक गुणयुक्तः कथं भवति इत्यपि उक्तवन्तः। किमर्थं तादृशं वदति? तादृशम् अवगच्छन्तु इति। इदानीम् एतस्य अन्वयः कथं भवति? नवमश्लोकस्य अन्वयः। हे भारत, भारत इति अर्जुनम् आह्वयति। सत्त्वं सुखे संजयति रजः कर्मणि तमः तु अज्ञानमावृत्य प्रमादे उत संजयति। तस्य अर्थः लिखितः अस्ति। हे अर्जुन, सत्त्वमार्गं यः अनुसरति सः सुखम् आनन्दम् अनुभवति। यः रजोमार्गम् अनुगच्छति सः कर्ममार्गे अग्रे गच्छति। तमोमार्गे यः अग्रे गच्छति तस्य तावत् ज्ञानस्य आच्छादनं भवति। तेन च सः सर्वदा प्रमादे एव भवति। कस्मिन् गुणे सः अस्ति इति अवगन्तुं शक्यते एतेन, अथवा कस्य गुणस्य आधिक्यमस्ति इति वयम् अवगन्तुं शक्नुमः। वस्तुतया गुणत्रयमपि भवति, सर्वत्रापि गुणत्रयमपि वयं द्रष्टुं शक्नुमः, किन्तु कस्य गुणस्य आधिक्यमस्ति इति अवगन्तुं शक्नुमः इति अत्र बोधयति। इदानीं शाङ्करभाष्ये भगवता किम् उक्तमस्ति इति पश्यामः। सत्त्वगुणं भवति चेत् कथं भवति, रजोगुणं भवति चेत् कथं भवति इति भगवान् तत्र विवरणं करोति। कथं सुखसङ्गेन सुखी अहम् इति विषयभूतस्य सुखस्य विषयिणी आत्मनि संश्लेषापादनं मृषा एव सुखे सञ्जनम् इति सा एषा अविद्या। सा हि विषयधर्मः विषयिणः भवति। इच्छादि च धृत्यन्तं क्षेत्रस्य एव विषयस्य धर्म इति उक्तं भगवता। एवमेव
सत्त्वगुणस्य विषये पूर्वम् उक्तमासीत्। तदनन्तरं रजोगुणस्य विषये किम् उक्तमस्ति? अतः अविद्या एव भवति, अविद्यया एव स्वकीय धर्मभूतया विषय विषयविवेक लक्षणया अस्वात्मभूते सुखे संजयति इव आसक्ति इव करोति, असंगम आसक्ति इव करोति, असुखिनं सुखिनम् इव। वस्तुतया सः असुखी अस्ति, सुखं नास्ति चेदपि अहं सुखी अस्मि इति सः चिन्तयति। कः? रजोगुणं भवति चेदपि, तमोगुणं भवति चेदपि, सत्त्वगुणं भवति चेदपि, गुणत्रयस्य अपि एवमेव अनुभवः इति उक्त्वा अनन्तरं वदति सत्त्वं सुखे संजयति। सत्त्वं सुखे संजयति, संजयति इत्युक्ते संश्लेषयति इति भगवान् अर्थ व्याख्यानं करोति। रजः कर्मणि हे भारत संजयति इति अनुवर्तते। अत्र रजः रजोगुणः कुत्र संजयति इति वदति? केन सह संश्लेषयति इति वदति? कर्मणि संजयते। ज्ञानं सत्त्वकृतं विवेकम् आवृत्य आच्छाद्य तु तमः स्वेन आवरणात्मना प्रमादे संजयति। तमोगुणः भवति चेत् प्रमादः, प्रमादे तस्य आश्लेषणं भवति। उत प्रमादो नाम प्राप्त कर्तव्याकरणम्। प्रमादमित्युक्ते किम् इति तत्र वदति। प्राप्तम् अस्ति किन्तु तद् वयं न कुर्मः, तादृशमेव। प्राप्तं चेदपि न कुर्मः, तदेव कर्तव्यम् अस्ति इति वयं जानीमः, तदपि अनिर्वहणं, तद् न करोति चेत् एवं भवति। यद् उक्तं तद् यदा कुर्वन्ति, उक्तं कार्यं कदा कुर्वन्ति गुणाः इति उच्यते। कदा गुणाः एकैकं प्रावर्तिकं करोति इति भगवान् अग्रिमश्लोके 10 श्लोके वदति। तद् वयम् अग्रिमसप्ताहे पश्यामः। इदानीं गुणत्रयस्य विषये, सत्त्वगुणं चेत् कथं भवति, रजोगुणं चेत् कथं भवति, तमोगुणं चेत् कथं भवति, एतत् त्रयमपि कथं वयम् अवगन्तुं शक्नुमः इति श्लोकचतुष्टये इदानीं व्याख्यानं कृतवन्तः। शाङ्करभाष्यसहितं वयं तस्य सामान्य अर्थचिन्तनमपि कृतवन्तः। अग्रिमश्लोके वयं 10 श्लोके तस्य सम्पूर्णविवरणं करोति। तदग्रिमवर्गे पश्यामः। समयः समाप्तः भवति। रजस्तमश्चाभिभूय सत्त्वं भवति भारत, रजःसत्त्वं तमश्चैव तमःसत्त्वं रजस्तथा त्रयमपि भवति इति वदन्ति अग्रिमे। एकत्र एक सत्त्वगुणमेव भवति इति न, रजोगुणमेव भवति इति न, तमोगुणमेव भवति इति न, त्रयमपि मिलन्ति, किन्तु कस्य गुणस्य प्रभावः तत्र भवति तदनुसृतं सत्त्वगुणयुक्तः, रजोगुणयुक्तः, तमोगुणयुक्तः इति वयं व्यवहरामः इति भगवान् बोधयति। अत्र अद्यतनवर्गं वयं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। पुनः अग्रिमसप्ताहे मिलामः। अवगच्छन्ति किल संस्कृतं? सामान्यतया अवगमनं भवति किल? उत्तमम्। उत्तमं भगिनि।
धन्यवादः। धन्यवादः सर्वे धन्यवादः महोदय। प्रणामः। धन्यवादः।